भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। शीतप्रभाय विद्महे षोडशकलाय धीमहि तन्नः सोमः प्रचोदयात्। अंगारकाय विद्महे भूमिपालाय धीमहि तन्नः कुजः प्रचोदयात्। बुधग्रहाय विद्महे इन्दुपुत्राय धीमहि तन्नः सौम्यः प्रचोदयात्। सुराचार्याय विद्महे सुरश्रेष्ठाय धीमहि तन्नो गुरुः प्रचोदयात्। रजताभाय विद्महे भृगुसुताय धीमहि तन्नः शुक्रः प्रचोदयात्। शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नो मन्दः प्रचोदयात्। शोकदन्ताय विद्महे उग्ररूपाय धीमहि तन्नो राहुः प्रचोदयात्। चित्रवर्णाय विद्महे सर्परूपाय धीमहि तन्नः केतुः प्रचोदयात्। अथ आदित्यहृदयम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्त अशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। रश्मिमते अनुष्टाभ्यां नमः समुद्यते तर्जनीभ्यां नमः देवासुरनमस्कृताय मध्यमाभ्यां नमः विवस्वते अनामिकाभ्यां नमः भास्कराय कनिष्ठिकाभ्यां नमः भुवनेश्वराय करतलकरपृष्ठाभ्यां नमः रश्मिमते हृदयाय नमः समुद्यते शिरसे स्वाहा देवासुरनमस्कृताय शिखायै वषटे विवस्वते कवचाय हुं भास्कराय नेत्रत्रयाय वौषटे भुवनेश्वराय अस्त्राय फटे। ध्यानम्